वायुपुराणं पूर्वार्धं पञ्चाशत्तमोऽध्यायः ज्योतिष्प्रचारः सूत उवाच अधप्रमाणमूर्ध्वं च वर्ण्यमानं निबोधत पृथिवी वायुराकाशम् आपो ज्योतिश्च पञ्चमम् अनन्तदातवो हेते व्यापकास्तु प्रकीर्तिताः जननी सर्वभूतानां सर्वभूतधराधरा नानाजनपदाकीर्णा नानादिष्टानपत्तना नानानदनदीशैला नैकजातिसमाकुला अनन्ता गीयते देवी पृथिवी बहुविस्तरा नदीनदसमुद्रस्तास्तताक्षुद्राश्रया स्थिताः पर्वतकाशसंस्ताश्च अन्तर्भूमिगताश्च याः आपोनन्ताश्च विज्ञेयास्तथाग्नि सर्वलौकिकः अनन्तपठ्यते चैव व्यापक सर्वसम्भवः तथाकाशमनालम्बं रम्यं नानाश्रयं स्मृतम् अनन्तं प्रतीतं सर्वं वायुश्चाकाशसम्भवः आपपृथिव्यामुदके पृथिवी चोपरि स्थिता आकाशञ्च परमदः पुनर्भूमि पुनर्जलम् एवमन्तमनन्तस्य भौतिकस्य न विद्यते पुरासुरैरभिहितं निश्चितं तु निबोधत भूमिर्जलमथाकाशं हितज्ञेया परम्परा स्थितिरेषा तु विज्ञेया सप्तमेऽस्मिन् रसातले दशयोजनसहस्रम् एकभौमं रसातलं साधुभिः परिविख्यातम् एकैकं बहुविस्तरं प्रथममतलं चैव सुतलं तु ततः परं विद्यात् वितलं बहुविस्तरम् ततो गभस्तलं नाम परतश्च महातलम् श्रीतलं च ततः प्राहुः पातालं सप्तमं स्मृतम् कृष्णभौमं च प्रथमं भूमिभागं च कीर्तितं पाण्डुभौमं द्वितीयं तु तृतीयं रक्तमृत्तिकम् पीतभौमं चतुर्थं तु पञ्चमं शर्करातलं षष्ठं शिलामयं चैव सौवर्णं सप्तमन्तलम् प्रथमे तु तले ख्यातं मसुरेन्द्रस्य मन्दिरम् नमोच्चैरिन्द्रशत्रोर्हे महानादस्य चालयम् पुरञ्च शङ्कुकर्णस्य कबन्धस्य च मन्दिरम् निष्कुलादस्य च पुरं प्रहृष्टजनसङ्कुलम् राक्षसस्य च भीमस्य शूलदन्तस्य चालयम् लोहिताक्षकलिङ्गानां नगरं श्वापदस्य तु
धनञ्जयस्य च पुरं माहेन्द्रस्य महात्मनः कालियस्य च नागस्य नगरं कलशस्य च एवं पुरसहस्राणिं नागदानवरक्षसां तले ज्ञेयानि प्रथमे कृष्णभौमेन संशयः द्वितीयेऽपि तले विप्रा दैत्येन्द्रस्य सुरक्षसः महाजम्भस्य च तथा नगरं प्रथमस्य तु हयग्रीवस्य कृष्णस्य निकुम्भस्य च मन्दिरम् शङ्काक्येयस्य च पुरं नगरं गोमुखस्य च राक्षसस्य च नीलस्य मेघस्य क्रतनस्य च पुरञ्च कुरुपादस्य महोष्णीशस्य चालयम् कम्बलस्य च नागस्य पुरमश्वतरस्य च कद्रुपुत्रस्य च पुरं तक्षकस्य महात्मनः एवं पुरसहस्राणि नागदानवरक्षसां द्वितीयेऽस्मिन् तले विप्राः पाण्डुभौमेन संशयः तृतीये तु तले ख्यातं प्रह्लादस्य महात्मनः अनुह्लादस्य च पुरं दैत्येन्द्रस्य महात्मनः तारकाख्यस्य च पुरं त्रिशिरसस्तता शिशुमारस्य च पुरं हृष्टपुष्टजनाकुलम् च्यवनस्य च विज्ञेयं राक्षसस्य च मन्दिरम् राक्षसेन्द्रस्य च पुरं कुम्भिलस्य करस्य च विराधस्य च क्रूरस्य पुरमुल्कामुखस्य च हेमकस्य च नागस्य तथा पाण्डुरकस्य च मणिमन्त्रस्य च पुरं कपिलस्य च मन्दिरम् नन्दस्य चोरगपतेर्वेशालस्य च मन्दिरम् नन्दस्य चोरगपतेर्विशालस्य च मन्दिरम् एवं पुरसहस्राणि नागदानवरक्षसां तृतीयेऽस्मिस्थले विप्राः पीतभौमेन संशयः चतुर्थे दैत्यसिंहस्य कालनेमिर्महात्मनः गजकर्णस्य च पुरं नगरं कुञ्जरस्य च राक्षसेन्द्रस्य च पुरं सुमालेर्बहुविस्तरम् मुञ्जस्य लोकनाथस्य वृकवक्त्रस्य चालयम् बहुयोजनसहस्रं बहुपक्षिसमाकुलं नगरं वैनतेयस्य चतुर्थेऽस्मिन् रसातले पञ्चमे शर्कराभौमे बहुयोजनविस्तृते विरोचनस्य नगरं दैत्यसिंहस्य धीमतः वैडोर्यस्याग्निजिह्वस्य हिरण्याक्षस्य चालयं पुरञ्च विद्युज्जिह्वस्य राक्षसस्य च धीमतः महामेघस्य च पुरं राक्षसेन्द्रस्य शालिनः कर्मारस्य च नागस्य स्वस्तिकस्य जयस्य च
एवं पुरसहस्राणि नागदानवरक्षसाम् पञ्चमेऽपि तथा ज्ञेयं शर्करानिलये सदा षष्ठे तले दैत्यपतेः केसरेर्नगरोत्तमम् स्वपर्वण सुलोम्नश्च नगरं महेशस्य च राक्षसेन्द्रस्य च पुरम् उत्क्रोशस्य महात्मनः राक्षसेन्द्रस्य च पुरम् उत्क्रोशस्य महात्मनः तत्रास्ते सुरसा पुत्रः शतशीर्षो मुदायुतः कश्यपस्य सुतश्रीमान् वासुकेर्नाम नागराट् एवं पुरसहस्राणि नागदानवरक्षसाम् षष्ठे तलेऽस्मिन् विख्याते शिलभौमेरसतले सप्तमे तु तले ज्ञेयं पाताले सर्वपश्चिमे पुरम्बले प्रमुदितं नरनारीसमाकुलम् असुराशिविषयपूर्णम् उद्धृतैर्देवशत्रुभिः मुचुकुन्दस्य दैत्यस्य तत्र वै नगरं महत् अनेकैर्दिति पुत्राणां समुदीर्णैर्महापुरैः तथैव नागनगरैर्हृद्धि मद्भिः सहस्रशः दैत्यानां दानवानां च समुदीर्णैर्महापुरैः उदीर्णैरक्षसावासैरनेकैश्च समाकुलम् पातालान्ते च विप्रेन्द्र विस्तीर्णे बहुयोजने आस्ते रक्तारविन्दाक्षो महात्मा ह्यजरामरः दौतशङ्कोदरवपोर्नीलवासा महाभुजः विशालभोगो द्युतिमांश्चित्रमालाधरो बली रुक्मशृङ्गावदातेन दीप्तास्येन विराजता प्रभुर्मुखसहस्रेण शोभते वै स कुण्डली सज्जिह्वामालया देवो लोलज्ज्वालानलार्चिषा ज्वालामाला परिक्षिप्तः कैलास इव लक्ष्यते सतो नेत्रसहस्रेण द्विगुणेन विराजता बालसूर्याभिताम्रेण शोभते स्निग्धमण्डलः तस्य कुन्देन्दुवर्णस्य अक्षमाला विराजते तरुणादित्यमालेव श्वेतपर्वतमूर्धनी जटाकरालोद्युतिमान् लक्ष्यते शयनासने विस्तीर्ण इव मेदिन्यां सहस्रशिखरो गिरिः महाभोगैर्महाभागैर्महानागैर्महाबलैः उपास्यते महातेजा महानागपति स्वयं सर्राजा सर्वनागानां शेषो नाम महाद्युतिः सा वैष्णवी यहि त्वनोर्मर्यादायां व्यवस्था सा वैष्णवी ह्यहितनोर्
मर्यादायां व्यवस्थिता सप्तैवमेते कथिता व्यवहार्या रसतलाः देवासुर महानागा राक्षसाद्युषेता सदा अत परमनालोक्यम् अगम्यं सिद्ध साधुभिः देवा मानुष्य विदितं व्यवहार विवर्जितं प्रतिव्यज्ञं भुवायूनां नभसश्च द्विजोत्तमाः महत्त्वमेव मृषिभिर् वर्ण्यते नात्र संशयः अत ऊर्ध्वं प्रवक्ष्यामि सूर्याचन्द्रमसोर्गतिं सूर्याचन्द्रमसावेतो भ्रमन्तो यावदेवतो प्रकाशत स्वभाभिस्तो मण्डलाभ्यां समस्थितो सप्तानां च समुद्राणां द्वीपानां तु स विस्तरः विस्तरार्धं पृथिव्यास्तो भवेदन्यत्र बाह्यतः पर्यासपारिमाण्यन्तो चान्द्रादित्यो प्रकाशतः पर्यासपारिमाण्येन भूमे स्तुल्यं दिवं स्मृतम् अवतेत्रीणिमान् लोकान् यस्मात् सूर्यपरिभ्रमन् अवधातु प्रकाशाख्यो ह्यवनात् स रविस्मृतः अतः परं प्रवक्ष्यामि प्रमाणं चन्द्रसूर्ययोः मही तत्त्वान् मही शब्दो यस्मिन् वर्षे निपात्यते अस्य भारतवर्षस्य विष्कम्भन्तु सुविस्तरम् मण्डलं भास्करस्याथ योजनानां निबोधत नवयोजनसहस्रो विस्तारो भास्करस्य तु विस्तारात्रेरगुणश्चास्य परेणाहोतमण्डलम् विष्कम्भो मञ्जलस्यैव भास्कराद्विगुणशशि अत पृथिव्यां वक्ष्यामि प्रमाणं योजनैः सह सप्तद्वीपसमुद्राय विस्तारो मञ्जलञ्जयत् इत्येतदिह सङ्ख्यातं पुराणं परिमाणतः तद्वक्ष्यामि प्रसङ्ख्याय साम्प्रतैरभिमानिभिः अभिमानिव्यतीता ये तुल्यास्ते साम्प्रतैरिह देवा ये वैह्यतीतास्ते रूपैर्नामभिरेव च तस्मात्तु साम्प्रतैर्देवैर् वक्ष्यामि वसुधातलम् देवस्तु सन्निवेशो वै साम्प्रतैरेव कृत्स्नशः शतार्धकोटिविस्तारा पृथिवी कृत्स्नत स्मृता तस्यावार्धप्रमाणेन मेरोर्वै चतुरन्तरम् पृथिव्यावार्धविस्तारो योजनाग्रात्प्रकीर्तितः मेरो मध्यात् प्रतिदिशं कोटिरेकादश स्मृताः तथा शतसहस्राणि एकोननवति पुनः पञ्चाशच्च सहस्राणि पृथिव्यावार्धविस्तरः पृथिव्याविस्तरं कृत्स्नं योजनैस्तन्निबोधत
तिस्रकोट्यस्तु विस्तारः संख्यात स चतुर्दिशम् तथा शत सहस्राणाम् एकोनाशीति रुच्यते सप्तद्वीप समुद्रायाः पृथिव्यास्त्वेष विस्तरः विस्तारात्रिगुणं चैव पृथिव्यन्तस्य मण्डलम् गणितं योजना ग्रन्थो कोट्यस्वेकादश स्मृताः तथा शत सहस्रं तु सप्तत्रिंशाधिकानि तु इत्येतद्वै प्रसंख्यातं पृथिव्यन्तस्य मण्डलम् तारकासन्निवेशस्य दिव्यावधिमण्डलम् पय्यासन्निवेशस्य भूमस्तावत्तु मण्डलम् पर्यासपारीमाण्डेन भूमेस्तुल्यं दिवं स्मृतम् सप्तानामपि लोकानाम् एतन्मानं प्रकीर्तितम् पर्यासपारीमाण्डेन मण्डलानुगतेन च उपर्योपरि लोकानां चत्रवत्परिमण्डलम् संस्थितिर्विहिता सर्वा येषु तिष्ठन्ति जन्तवः एतदण्डकटाहस्य प्रमाणं परिकीर्तितम् अण्डस्यान्त द्विमे लोकाः सप्तद्वीपा च मेदिनी भूर्लोकस्व भुवश्चैव तृतीयस्वरीति स्मृतः महर्लोको जनश्चैव तपःसत्यश्च सप्तमः एते सप्त कृता लोकाश्चत्राकारा व्यवस्थिताः स्वकैरावरणैः सूक्ष्मैर्धार्यमाणा पृथक् पृथक् दशभागादिकाभिश्च ताभिप्रकृतिभिर्बहिः धार्यमाणा विशेषैश्च समुत्पन्नैः परस्परम् अस्याण्डस्य समन्ताच्च सन्निविष्टो घनो दधिः पृथिवीमण्डलं कृत्स्नं घनतो येन धार्यते घनो दधिपरेणात धार्यते घनतेजसा बाह्यतो घनतेजस्तु तिर्यगोर्ध्वन्तो मण्डलम् रमन्तात्वनवातेन दार्यमाणं प्रतिष्ठितं घनवात्तात्तताकाशम् आकाशञ्च महात्मना भूतादिनावृतं सर्वं भूतादिर्महतावृतः वृतो महानन्तेन प्रधानेन व्ययात्मना पुराणे लोकपालानां प्रवक्ष्यामि यथाक्रमम् ज्योतिर्गणप्रचारस्य प्रमाणं परिवक्ष्यते मेरो प्राच्यां दिशि तथा मानसस्यैव मूर्धनि वस्वोकसारा माहेन्द्री पुण्या हेम परिष्कृता दक्षिणेन पुनर्मेरोर्मानसस्यैव मूर्धनि वैवस्वतो निवसति यमसंयमने पुरे प्रतीच्यान्तो पुनर्मेरोर्मानसस्यैव मूर्धनि सुखनाम पुरे रम्या वरुणस्यात् धीमतः
देश्योत्तरस्यामेरोस्तो मानसस्यैव मूर्धनि तुल्यमाहेन्द्रपुर्यतो सोमस्यापि विभावरी मानसोत्तरपृष्ठे तो लोकपालाश्चतुर्दिशम् स्थिता धर्मव्यवस्थायै लोकसंरक्षणाय च लोकपालो परिष्ठातो सर्वतो दक्षिणायने काष्ठागतस्य सौर्यस्य गतिर्याता निबोधत दक्षिणे प्रक्रमे सूर्यः क्षिप्ते शुरिव सर्पति ज्योतिषां चक्रमादाय सततं परिगच्छति मध्ये गश्चामरावत्यां यदा भवति भास्करः वैवस्वते संयमने उदयस्तत्र उच्यते सुखायां अर्धरात्रञ्च मध्यगस्याद्रवीर्यदा सुखायामत वारुण्याम् उत्तिष्ठन् स तु दृश्यते विभायामर्धरात्रं स्यान्माहेन्द्रियामस्तमिति च तदा दक्षिणपूर्वेषाम् अपराह्नो विधीयते दक्षिणापरदेश्यानां पूर्वाह्न परिकीर्त्यते तेषामपररात्रञ्च ये जना उत्तरापते देशा उत्तरपूर्वा ये पूर्वरात्रं तु तं प्रति एवमेवोत्तरेष्वर्को भवनेषु विराजते सुखायामत वारुण्या मध्याह्ने चार्यमायदा विभावर्यां सोमपुर्याम् उत्तिष्ठति विभावसुः रात्र्यर्धं चामरावत्याम् अस्तमेति यमस्य च सोमपुर्यां विभायां तु मध्याह्ने स्याद्दिवाकरः महेन्द्रस्यामरावत्यामुत्तिष्ठति यदा रविः अर्धरात्रं संयमने वारुण्यामस्तमेति च सशीघ्रमेति पर्येति भस्करोलात् चक्रवत् भ्रमन् वै भ्रममाणानि वृक्षाणि गगने रविः एवं चतुर्षु द्वीपेषु दक्षिणान्तेन सर्पति उदयास्तमनेन सा उत्तिष्ठति पुनः पुनः पूर्वाह्ने च पराह्ने तु द्वौ द्वौ देवालयौ तु सः तपत्येकं तु मध्याह्ने तैरेव तु सुरश्मिभिः उदितो वर्धमानाभिरामध्याह्नं तपन् रविः अतः परं ह्रसन्तिभिर्गोभिरस्तं स गच्छति उदयास्तमयाभ्यां हि स्मृते पूर्वापरे दिशो उदयास्तमयाभ्यां हे स्मृते पूर्वापरे दिशो यावत् पुरस्तात्तपति तावत् पृष्ठे तु पार्श्वयोः यत्रोद्यं दृश्यते सूर्यस्तेषां स उदयस्मृतः यत्र प्रणाशमायाति तेषामस्तस उच्यते सर्वेषामुत्तरे मेरोर्लोकालोकस्तु दक्षिणे
विदूरभावादर्कस्य भूमेर्लेखावृतस्य च क्रियन्ते रश्मयो यस्मात् तेन रात्रौ न दृश्यते ग्रहनक्षत्रताराणां दर्शनं भास्करस्य च उच्चायस्य प्रमाणेन ज्ञेयमस्तमनोदयम् शुक्लच्छायोऽग्निरापश्च कृष्णच्छाया च मेदिनी विदूरभावादर्कस्य उद्यातस्य विरश्मिता रक्तभावो विरश्मित्वात् रक्तत्वाच्चाप्यनुष्णथा लेखयावस्थितः सूर्यो यत्र यत्र तु दृश्यते ऊर्ध्वं गतः सहस्रं तु योजनानां स दृश्यते प्रभाहे सौरीपादेन अस्तङ्गच्छति भास्करे अग्निमाविशते रात्रौ तस्माद्दूरात् प्रकाशते उदितस्तु पुनः सूर्यः अस्तमाग्नेयमाविशत् संयुक्तो वह्निना सूर्यस्ततः सत्तपते दिवा प्रकाश्यञ्च ततोष्ण्यञ्च सूर्याग्नेः च तेजसि परस्पराणुप्रवेशात् परस्पराणुप्रवेशादाप्यायेते दिवानिशम् उत्तरे चैव भूम्यर्धे तथा तस्मिंश्च दक्षिणे उत्तिष्ठते तथा सूर्ये रात्रिराविशते त्वपः तस्मात्ताम्रा भवन्त्यापो दिवा रात्रिप्रवेशनात् अस्तं याते पुनः सूर्ये दिनं वै प्रवेशत्यपः तस्माच्छुक्ला भवन्त्यापो नक्तमह्न प्रवेशनात् एतेन क्रमयोगेन भूम्यर्धे दक्षिणोत्तरे उदयास्तमनेर्कस्य अहोरात्रं विशत्यपः दिनं सूर्यप्रकाशाख्यं तामसि रात्रिरुच्यते तस्मात् व्यवस्थिता रात्रिः सूर्यावेक्ष्य महस्मृतम् एवं पुष्करमध्येन यदा सर्पति भास्करः त्रिंशां शकन्तो मेदिन्या मुहूर्तेनैव गच्छति योजनाग्रान् मुहूर्तस्य इमां संख्यां निबोधत पूर्णं शतसहस्राणाम् एकत्रिंशत् तु सा स्मृता पञ्चाशत्तु तान्यानि सहस्राण्यधिकानि तु मौहूर्तिकी गतिर् एषा सूर्यस्य तु विधीयते एतेन गतियोगेन यदा कष्टान् तु दक्षिणां पर्यागच्छेत् तदादित्यो माघे काष्टान्तमेव हि सर्पते दक्षिणायां तु काष्टायां तन्निबोधत नवकोट्य प्रसंख्याता योजनै परिमण्डलम् तथा शतसहस्राणि चत्वारिंशच्च पञ्च च अहोरात्रात् पतङ्गस्य गतिरेषा विधीयते दक्षिणात् विनिवृत्तोऽसौ विषुवस्तु
तो यदा रविः क्षीरोदस्य समुद्रस्य उत्तरान्तदिशश्चरन् मण्डलं विश्ववद्यापि योजनैस्तन्निबोधत तिस्रकोट्यस्तु विस्तीर्णा विश्ववद्यापि सा स्मृता तथा शतसहस्राणाम् अशीत्येकाधिका पुनः श्रवणे चोत्तरां काष्ठा चित्रभाणुर्यदा भवेत् शाकद्वीपस्य षष्टस्य उत्तरान्तादिशश्चरन् उत्तरायां च काष्ठायां प्रमाणं मण्डलस्य च योजनाग्रात् प्रसङ्ख्याता कोटिरेका तु सा द्विजैः अशीतिर्नियूतानि है योजनानां तथैव च अष्टपञ्चाशतञ्चैव योजनान्यधिकानि तु नागवीत्युत्तरावीथि अजवीथि च दक्षिणा मूलं चैव तथा षाढे ह्यजवीत्युदयस्त्रयः अभिजित् पूर्वतः स्वातेर्नागवीत्युदयास्त्रयः काष्ठयोरन्तरं यच्च तद्वक्ष्ये योजनैः पुनः एतच्च तत्सहस्राणाम् एकत्रिंशोत्तरं शतम् त्रयस्त्रिंशधिकाश्चान्ये त्रयस्त्रिंशच्च योजनैः काष्ठयोरन्तरं ह्येतत् योजनाग्रात् प्रतिष्ठितम् काष्ठयोर्लेखयोश्चैव अन्तरे दक्षिणोत्तरे ते तु वक्ष्यामि सङ्ख्याय योजनैस्तन्निबोधत एकैकमन्तरन्तस्य नियूतान्येकसप्ततिः सहस्रान्यतिरिक्ताश्च ततोऽन्या पञ्चसप्ततिः लेख्योकाष्ठयोश्चैव बह्याभ्यन्तरयो स्मृतम् अभ्यन्तरन्तो पर्येते मण्डलान्युत्तरायणे बाह्यतो दक्षिणे चैव सततन्तो यथाक्रमम् मण्डलानां शतं पूर्णम् अशीत्यधिकमुत् तरम् चरते दक्षिणे चापि तावदेव विभावसुः प्रमाणं मण्डलस्याथ योजनाग्राण्निबोधत एकविंशतियोजनानां सहस्राणि समासतः शते द्वे पुनरप्यन्ये योजनानां प्रकीर्तिते एकविंशतिभिश्चैव योजनैरधिकैर्हिते एतत्प्रमाणमख्यातं योजनैर्मण्डलं हि तत् विष्कम्भो मण्डलस्यैष तिर्यक्सतु विधीयते प्रत्यहञ्चरते तानि सूर्यो वैमण्डलक्रमम् कुलालचक्रपर्यन्तो यथा शीघ्रं निवर्तते दक्षिणे प्रक्रमे सूर्यस्तथा शीघ्रं निवर्तते तस्मात् प्रकृष्टां भूमिं च कालेनाल्पेन गच्छति सूर्यो द्वादशभिः शीघ्रं मुहूर्तेर्दक्षिणोत्तरे सूर्यो द्वादशभिः शीघ्रं मुहूर्तेर्दक्षिणोत्तरे
त्रयोदशार्धमृक्षाणाम् अह्नानुच्चरते रविः मुहूर्तैस्तावद्रुक्षाणि नक्तमष्टादशैश्चरन् कुलालचक्रमध्यस्थो यथा मन्दं प्रसर्पति ततोदगयने सूर्यः सर्पते मन्दविक्रमः त्रयोदशार्धमर्धेन वृक्षाणां चरते रविः तस्माद्दीर्घेन कालेन भूमिमिल्पां निगच्छति अष्टादश मुहूर्तैस्तु उत्तरायन पश्चिमम् अहर्भवति तच्चापि चरते मन्दविक्रमः त्रयोदशार्धमर्धेन वृक्षाणां चरते रविः मुहूर्तैस्तावद्वृक्षाणि नक्तमष्टादशैश्चरन् ततो मन्दतरं ताभ्यां चक्रं भ्रमति वै यथा मृत्पिण्ड इव मध्यस्थो ध्रुवो भ्रमति वै यथा त्रिंषण्मुहूर्ताणि बाहोरात्रं ध्रुवो भ्रमन् उभयो काष्ठयोर्मध्ये भ्रमते मण्डलानि सह कुलालचक्रनाभिस्तु यथा तत्रैव वर्तते ध्रुवस्तथा हि विज्ञेयस्तत्रैव परिवर्तते उभयो काष्ठयोर्मध्ये भ्रमतो मण्डलानि तु दिवानक्तञ्च सूर्यस्य मन्दाशीघ्रा च वै गतिः उत्तरे प्रक्रमेद्विन्दो दिवा मन्दा गतिस्मृता तथैव च पुनर्नक्तं शीघ्रा सूर्यस्य वै गतिः दक्षिणे प्रक्रमे चैव दिवा शीघ्रं विधीयते गति सूर्यस्य नक्तं वै मन्दा चापि तथा स्मृता एवं गतिविशेषेण विभजन् रात्र्यहाणितो तथा विचरते मार्गं समेन विषमेण च लोकालोके स्थिता एते लोकपालाश्चतुर्दिशम् अगस्त्यश्चरते तेषाम् उपरिष्टजवेन तु भजन्न सावहोरात्रम् एवं गतिविशेषणैः दक्षिणे नागवित्यायां लोकालोकस्य चोत्तरम् लोकसन्तारको हेश वैश्वानरपतात् बहिः पृष्टे यावत् प्रभासौरे पुरस्तात् सम्प्रकाशते पार्श्वयो पृष्टतस्तावल्लोकालोकस्य सर्वतः योजनानां सहस्राणि दशोर्द्वन्तोच्छ्रितो गिरिः प्रकाशश्च प्रकाशश्च सर्वतः परिमण्डलः नक्षत्रचन्द्रसूर्याश्च ग्रहास्तारागणैः सह अभ्यन्तरं प्रकाशन्ते लोकालोकस्य वै गिरिः एतावानेव लोकस्तु निरालोकस्त्वतः परं लोकालोक एकधातु निरालोकस्त्वनेकधा लोकालोकं तु संधत्ते
यस्मात् सूर्य परिग्रहम् तस्मात् संध्येति तामाहोर् उषाव्युष्ट्योर् यदंतरम् उषा रात्रि स्मृता विप्रेर् व्युष्टिश्चापि त्वः स्मृतम् सूर्यं हि ग्रसमानानां संध्याकाले हि रक्षसाम् प्रजापति नियोगेन शापस्तेषां दुरात्मनाम् अक्षयत्वं च देहस्य प्रापिता मरणं तथा तिस्रकोट्यस्तु विख्याता मन्देहा नाम राक्षसाः प्रार्थयन्ते सहस्रांशम् उदयन्ते दिने दिने तापयन्तो दुरात्मानः सूर्यमिच्छन्ति खादितुम् अतः सूर्यस्य तेषां च युद्धमासीत् सुदारुणम् ततो ब्रह्मा च देवाश्च ब्राह्मणाश्चैव सत्तमाः सन्ध्येति समुपासन्तः क्षेपयन्ति महाजलम् ओंकार ब्रह्म संयुक्तं गायत्र्या चाभिमन्त्रितम् ओंकार ब्रह्म संयुक्तं गायत्र्या चाभिमन्त्रितम् तेन दह्यन्ति ते दैत्या वज्रभूतेन वारिणा ततः पुनर्महातेजा महाद्युति पराक्रमः योजनानां सहस्राणि ऊर्ध्वमुत्तिष्ठते शतम् ततः प्रयाति भगवान् ब्राह्मणे परिवारितः वालकिल्यैश्च मुनिभिः कृतार्थैः समरीचिभिः काष्ठानि मेषा दश पञ्च चैव त्रिंशच्च काष्ठा गणयेत् कलान्तम् त्रिंशत् कलाश्चैव भवेन्मुहूर्तस्तैस्त्रिंशता रात्र्यहनि समेते ह्रासवृद्धि त्वहर्भागैर्दिवसानां यथाक्रमम् सन्ध्यामुहूर्तमानन्तो ह्रासे वृद्धौ समास्मृता लेखा प्रभृत्यतादित्ये त्रिमुहूर्ता गते तु वै प्रातस्तनस्मृतकालो भागस्वह्नस पञ्चमः तस्मात् प्रातस्तनात् कालात् त्रिमुहूर्तस्तु सङ्गवः मध्याह्नस्त्रिमुहूर्तस्तु तस्मात् कालाच्च सङ्गवात् तस्मान्मध्यन्दिनात् कालात् अपराह्न इति स्मृतः त्रय एव मुहूर्तास्तु तस्मात् कालाच्च मध्यमात् अपराह्णे व्यतिपाते कालसायाह्न उच्यते दश पञ्च मुहूर्ताद्वये मुहूर्तास्त्रय एव च दश पञ्च मुहूर्तं वै अहर्विशुवति स्मृतम् दश पञ्च मुहूर्ताद्वये रात्रिन्दिवमिति स्मृतम् वर्धते ह्रसते चैव अयने दक्षिणोत्तरे अहस्तु ग्रसते रात्रिं रात्रिस्तु ग्रसते त्वः शरद्वसन्तयोर्मध्ये विशुवन्तद्विभाव्यते
अहोरात्रं कलाश्चैव सप्त सोमस्समश्रुते तथा पञ्चदशाहाणे पक्ष इत्याभिधीयते द्वौ पक्षौ च भवेन्मासो द्वौ मासावन्तरावृतुः ऋतुत्रयमयनं स्याद्वयने वर्षमुच्यते निमेषाधिकृतकालः कष्टाया दश पञ्च च कलायास्त्रिंशत् काष्ठा मात्रा घीतिद्वयात्मिका शतघ्नैकोणकास्त्रिंशन्मात्रा त्रिशत् षडुत्तरा द्विषष्टिभाक्त्रयोविंशन्मात्रायाञ्च चल भवेत् चत्वारिंशत् सहस्राणि शतान्यष्टौ च विद्युतिः सप्तत्तिञ्चापि तत्रैव नवतिं विद्धि निःस्वये चत्वार्येव शतान्याहोर्विद्युतो वैधसंयुगे चरांशो एष विज्ञेयो नालिकाच्चात्र कारणम् संवत्सरादय पञ्च चतुर्मानविकल्पिताः निश्चय सर्वकालस्य युग इत्यभिधीयते संवत्सरस्तु प्रथमो द्वितीय परिवत्सरः यद्वत्सरस्तु तृतीयस्तो चतुर्थश्चानुवत्सरः पञ्चमो वत्सरस्तेषां कालस्तु परिसञ्जितः विंशशतं भवेत्पूर्णं पर्वणां तु रवेर्युगम् एतान्यष्टादशत्रिंशत् उदयो भास्करस्य च एतान्यष्टादशत्रिंशत् उदयो भास्करस्य च ऋतवस्त्रिंशत् सौरा अयनानि दशैव तु पञ्चत्रिंशत् शतं चापि षष्टिर्मासाश्च भास्करः त्रिंशदेव त्वहोरात्रं स तु मासश्च भास्करः एकषष्टिस्त्वहोरात्रा धनुरेको निभाव्यते अहनान्तु त्रयधिका अह्नान्तु त्रयधिकाशीतिः शतं चाप्यधिकं भवेत् मानं तच्चित्रभानोस्तु विज्ञेयं भुवनस्य तु सौरः सौम्यं तु विज्ञेयं नक्षत्रं सावनं तथा नामान्येतानि चत्वारि यै पुराणं विभाव्यते के तस्योत्तरतश्चैव शृङ्गवान्नाम पर्वतः त्रीणि तस्य तु शृङ्गाणि स्पृशन्तीव नभस्तलम् तैश्चापि शृङ्गवान्नाम सर्वतश्चैव विश्रुतः एकमार्गश्च विस्तारो विष्कम्भश्चापि कीर्तितः तस्य वै सर्वतशृङ्गं मध्यमन्तद्धीरन्मयम् दक्षिणं राजतञ्चैव शृङ्गं तु स्फटिकप्रभम् सर्वरत्नमयं चैकं शृङ्गमुत्तरमुत्तमम् एवं कोटैस्त्रिभिशैलैः शृङ्गवानिति विश्रुतः यत्तद्विशोवतं शृङ्गं तदर्कप्रतिपद्यते
शरद्वसन्तयोर्मध्ये मध्यमां गतिमास्थितः अहस्तुल्यामथो रात्रिं करोतीति मीरापहः हरिताश्च हया दिव्यास्ते नियुक्ता महारथे अनुलिप्ता इव भान्ति पद्मरक्तैर्गभस्तिभिः मे शान्ते च तुलान्ते च भास्करोदयत स्मृताः मुहूर्ता दश पञ्चैव अहोरात्रिश्च तावती कृत्तिकानां यदा सूर्यः प्रथमांश गतो भवेत् विशाखानां तथा ज्ञेयश्चतुर्थांशे निशाकरः विशाखायां यदा सूर्यश्चतेंशं तृतीयकम् तदा चन्द्रं विजानीयात् कृत्तिका शिरसि स्थितम् विशुवन्तं तदा विद्यात् एव माहुर्महर्षयः सूर्येन विशुवं विद्यात् कालं सोमेन लक्षयेत् समारात्रेरहश्चैव यदा तद्विशुवद्भवेत् तदा दानानि देयानि पितृभ्यो विशुवत्यपि ब्राह्मणेभ्यो विशेषेण मुखमेतत्तु दैवतम् ओणरात्राधिमासौ च कलाकाष्ठा मुहूर्तकाः पौर्णमासी तथा ज्ञेया अमावास्या तथैव च सिनीवाली कुहुश्चैव राकाचानुमतिस्तता तपस्तपस्यो मधुमाधवौ च शुक्रशुचिश्चायनमुत्तरं स्यात् नभो नभश्योत यिषुः सहोर्जः सहस्रहस्याविति दक्षिणं स्यात् संवत्सरास्ततो ज्ञेयाः पञ्चाब्दा भ्रमणसुताः तस्मात् ऋतवो ज्ञेया ऋतवो ह्यन्तरा स्मृताः तस्मादनुमुखाज्ञेया अमावास्यास्य पर्वणः तस्मात् विशुवं ज्ञेयं पितृदैवहितं सदा एवं ज्ञात्वा न मुह्येत दैवे पित्रे च मानवः तस्मात् स्मृतं प्रजानां वै विशुवत् सर्वगं तु सदा तस्मात् स्मृतं प्रजानां वै विशुवत् सर्वगं सदा आलोकान्तस्मृतो लोको लोकान्तो लोक उच्यते लोकपालास्थितास्तत्र लोकालोकस्य मध्यतः चत्वारस्ते महात्मानस्तिष्ठन्त्याभूत् सम्प्लवात् सुधामा चैव वैराजः कर्दमशङ्कृपस्तथा हिरण्यलोमा पर्जन्यः केतुमाञ्जात निश्चयः निर्द्वन्द्वानिरभिमाना निस्तन्त्रा निष्परिग्रहाः लोकपालास्थिता हेते लोकालोके चतुर्दिशम् उत्तरं यदगस्त्यस्य अजवीत्याश्च दक्षिणं पित्रयाणः स वै पन्था वैश्वानरपथाद् बहिः तत्र सते प्रजावन्तो मुनयो ह्यग्निहोत्रिणः लोकस्य सन्तानकराः क
त्रयाणे प्रतिष्ठिताः भूतारम्भ कृतं कर्म आशिषा ऋत्विगुच्यते प्रारभन्ते लोककामास्तेषां पन्थास दक्षिणः चलितन्ते पुनर्धर्मं स्थापयन्ति युगे युगे संतत्या तपसा चैव मर्यादाभिश्रुतेन च जायमानास्तु पूर्वे वै पश्चिमानां गृहेषु च पश्चिमाश्चैव जायन्ते पूर्वेषां निधनेष्वपि एवमावर्तमानास्ते तिष्ठन्त्या भूतसंप्लवात् अष्टाशीति सहस्राणि मुनीनां गृहमेधिनां सवितुर्दक्षिणं मार्गं श्रिता ह्याचन्द्रतारकं क्रियावतां प्रसङ्क्येत्या ये श्मशानानि भेजिरे लोकशव्यवहारेण भूतारम्भकृतेन च इच्छा द्वेष प्रकृत्या च मैथुनोपगमेन च तथा काय कृतेनेह सेवनात् विषयस्य च एतैस्तैकारणैः सिद्धाः श्मशानानि हि भेजिरे प्रजेशिनस्ते मुनयो द्वापरेष्विह जज्ञिरे नागवीत्युत्तरे यच्च सप्तर्षिभ्यश्च दक्षिणम् उत्तरस्सवित्वपन्ता देवयानस्तु सस्मृतः यत्र ते वासिनः सिद्धा विमला ब्रह्मचारिणः सतन्ते जुगुप्सन्ते तस्मान्मृत्युर्जितस्तुतैः अष्टाशीतिसहस्राणि तेषामप्युर्ध्वरेतसाम् उदकोपन्तानमर्यं नः श्रिता ह्याभूतसंप्लवात् इत्येतैः कारणैः शुद्धैस्ते मतत्वं हि भेजिरे आभूतसंप्लवस्थानम् अमृतं विभाव्यते आभूतसंप्लवस्थानम् अमृतत्वं विभाव्यते त्रैलोक्यस्थितिकालोऽयम् अपुनर्मार्गगामिनः ब्रह्महत्याश्वमेधाभ्यां पुण्यापापकृतो परम् आभूतसंप्लवान्ते तु क्षीयन्ते ह्युर्ध्वरेतसः ऊर्ध्वोत्तरमृषिभ्यस्तु ध्रुवो यत्रास्ति वैस्मृतम् एतत् विष्णोपदं दिव्यं तृतीयं व्योम्नि भास्वरम् तत्र गत्वा न शोचन्ते तद्विष्णो परमं पदं धर्मध्रुवात्यास्तिष्ठन्ति यत्र ते लोकसाधकाः इति श्रीमहापुराणे वायुप्रोक्ते ज्योतिष्प्रचारो नाम पञ्चाशत्तमोऽध्यायः।